अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्य श्रव्य माध्यमेन तेलंगाना राज्यस्य चेरलापल्ली न्यू टर्मिनल इत्येतस्य रेलस्थानकस्य कुर्यात् उद्घाटनं। नूतनस्य जम्मू रेल संभागं समेत्य अनेकासां रेल परियोजनानामपि अद्य भवेत् समारम्भः। पटना नगरस्य गांधी मैदान इत्यतः आरक्षिभिः निगडितः प्रशान्तकिशोरः बिहारलोकसेवायोगस्य परीक्षां निरस्तां कारयितुम् अनिश्चितकालीनम् आमरणविरोधप्रदर्शनं कुर्वन् आसीत्। असौ जनसुराजदलप्रमुखः। यूनियन कार्बाइड सम्बद्धे प्रकरणे अद्य शीर्षन्यायालये भवेत् वादश्रवणम्। विषाक्तावकरस्य भोपालतः पीथमपुरं प्रति प्रेषणं, तत्र च नष्टीकरणं न भवेत् इत्यस्ति पृच्छा। सम्पूर्णे उत्तरभारते निहारस्य शीतलहर्याः च प्रकोपः प्रवर्तमानः। दृश्यतायां न्यूनताकारणेन रेलसेवाः विमानसेवाः च प्रभाविताः। प्रयागराजे महाकुंभायोजनक्रमः आगतप्रायः। देशविदेशेभ्यः श्रद्धालूनाम् आगमनं समारब्धम्। आरक्षिमहानिदेशकः प्रशान्तकुमारः सुरक्षाव्यवस्थाः समीक्षितवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यमाध्यमेन विभिन्नानां रेल परियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। जम्मूकाश्मीरे सम्पर्कं संवर्धयन् प्रधानमन्त्री नरेन्द्र मोदी नवजम्मू रेल संभागस्य उद्घाटनं कुर्यात्। अनेन पदक्षेपेण जम्मूकाश्मीरे अथ समीपवर्ति क्षेत्रेषु च सम्पर्कः वर्धिष्यते इति आशास्यते। अपरतः तेलंगानाराज्ये 13,400 कोटिरूप्यकमितस्य चेरलापल्ली न्यू टर्मिनल डिविजन इत्येतस्य अपि उद्घाटनम् असौ कुर्यात्। प्रधानमन्त्री पूर्वीयतटरेल सम्बद्धस्य रायगड़ा रेल संभागस्य भवनस्य अपि आधारशिलां स्थापयेत्। सुखदयात्रा संवलितं पर्यावरणानुकूलम् इदं रेलस्थानकं सिकन्दराबाद हैदराबाद सदृशेषु रेलमार्गेषु जनसम्मर्दं न्यूनीकरिष्यति। प्रधानमन्त्री पूर्वतटसम्बद्धस्य रायगड़ा रेल संभागभवनस्य आधारशिलां स्थापयेत्, येन हि ओडिशाराज्यम् आन्ध्रप्रदेशं च समेत्य समीपवर्तिषु क्षेत्रेषु सम्पर्कः संवर्धेत। क्षेत्रस्य समग्र सामाजिकार्थिकविकासः अनेन भवेत् इत्यपि अनुमीयते। प्रधानमन्त्री नरेन्द्र मोदी दिल्ल्यां 200,12 कोटिरूप्यकात्मिकीनां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। एतदन्तर्गतम् असौ साहिबाबाद इत्यतः न्यू अशोकनगरं यावत् 13 किलोमीटर मितस्य नमो भारत रेल कॉरिडोर इत्येतस्य उद्घाटनं कृतवान्। अथ अनेन रेलमार्गेण यात्रा अपि कृता। एषः रेलमार्गः 600,400 कोटिरूप्यकैः निर्मितः अस्ति। सहैव मेट्रो रेलयानस्य 2.8 किलोमीटर परिमितस्य चतुर्थचरणस्य जनकपुरी कृष्णा पार्क इत्येतस्य संभागस्य अपि असौ उद्घाटनं कृतवान्। अथ 26 किलोमीटर परिमितस्य रिठाला कुण्डली संभागस्य मेट्रो रेलमार्गस्य आधारशिलाम् अपि असौ स्थापितवान्। रोहिणी क्षेत्रे च केन्द्रीयायुर्वेद शोध संस्थानस्य अपि आधारशिलां प्रधानमन्त्री संस्थापितवान्। दिल्ल्यां रोहिणी क्षेत्रस्थिते जापानी पार्क इत्यत्र प्रधानमन्त्री एकां जनसभां सम्बोधितवान्। सम्बोधनक्रमे सः दिल्ली प्रशासनाधिरूढम् आम आदमी पार्टीति दलम् आपत्स्वरूपं संसूचितवान्। असौ उक्तवान् यत् विगतेषु 10 वर्षेषु केन्द्रप्रशासनस्य योजनाः विफलाः कर्तुं दिल्ली प्रशासनं तत्र कार्यरतमस्ति। सः एतदपि उक्तवान् यत् दिल्ल्यां प्रतिस्थलं मेट्रो रेल सुविधा केन्द्रप्रशासनेन विहिता, अथ विद्युत् सञ्चालितानि आधुनिक सुविधा संवलितानि बस् यानानि अपि अस्माभिः एव प्रदत्तानि सन्ति। परम् आपत्संवलितम् आपदलं दृष्टिहीनं सत् नीतिहीनं क्रियाहीनम् अपि अस्ति इति।
प्रधानमंत्री तत्रैव उक्तवान् दिल्ल्यां ऋतुः या कापि भवतु प्रदेशप्रशासनेन दिल्ली आपत्केन्द्रत्वेन निर्मिता अस्ति। ग्रीष्मर्तौ जलसमस्या, वर्षर्तौ जलप्लवसमस्या, शीतर्तौ प्रदूषणसमस्या, मालिन्यसमस्या च एतादृशी स्थितिः कृता अस्ति दिल्ल्याः प्रशासकैः। अपि च असौ स्मारितवान् यदा कोरोना समये दिल्लीवासिनः ऑक्सीजन सिलेंडर अर्थात् प्राणवायुभाण्डानां कृते अथ औषधिभ्यः इतस्ततः अटन्तः आसन् तदा दिल्ल्यां राजप्रासादः निर्मीयमाणः आसीत्। निर्धारितात् व्ययात् त्रिगुणितः अधिकः धनराशिः तत्र एतैः व्ययीकृतः। पटनानगरस्थिते गांधी मैदान इति स्थले अनिश्चितकालीनम् आमरणविरोधप्रदर्शनं कुर्वन् जनसुराजदलस्य प्रमुखः प्रशान्तकिशोरः पटनारक्षिबलेन निगडितः। सममेव आरक्षिबलेन गांधी मैदान इत्यस्य तत्स्थलमपि रिक्तं कारितं यत्र असौ विरोधप्रदर्शनं कुर्वन् आसीत्। जनसुराजदलप्रमुखः बिहारलोकसेवायोगस्य परीक्षां निरस्तीकृत्य पुनः परीक्षाम् अनुष्ठातुं याचमानः विरोधप्रदर्शनं कुर्वन् आसीत् इति। ओडिशाराज्यस्य राजधान्यां प्रथमतया भारतीयप्रवासिदिवसस्य आयोजनं भविष्यति। जनवरी मासस्य 9 दिनाङ्के प्रधानमन्त्री नरेन्द्र मोदी 18क्रमिकस्य प्रवासी भारतीयदिवससम्मेलनस्य उद्घाटनं करिष्यति। त्रिदिवसव्यापिनः अस्य सम्मेलनस्य समापनकार्यक्रमे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या सहभागं विधास्यति। एतं कार्यक्रमं समालक्ष्य राज्यप्रशासनेन सवेगं सहर्षं च सज्जताः क्रियमाणाः सन्ति। ओडिशाराज्यस्य मुख्यसचिवः मनोज आहूजाः आयोजनस्य सज्जताः निरीक्ष्य आयोजनसम्बद्धानि सर्वाणि कार्यक्रमाणि ससमयं पूरयितुं समादिशत् इति। ये हमारे लिए एक अपॉर्चुनिटी है उड़ीसा के लिए, उड़ीसा को शोकेस करने के लिए, क्योंकि पूरा विश्व से प्रवासी भारतीय आएंगे तो ये बड़ा एक तरह से उड़ीसा का जो संस्कृति है, कल्चर है, टूरिज्म है, इंडस्ट्री, इसके बारे में हम सबको बता पाएंगे। और निश्चय अगर जो लोग आएंगे जिनका अच्छा यहाँ पे अनुभव होगा, एक्सपीरियंस होगा, वो वापस जाके भी बाकियों से भी ये बात करेंगे। तो हम आशा करते हैं एक बड़ा अच्छा मौका है उड़ीसा को शोकेस करने के लिए। और हम ये भी आशा करते हैं सारे उड़ीसा वासी और जो भुवनेश्वर वासी हैं कि जो बाहर से लोग आएंगे उनका एक यहाँ पे अच्छा एक्सपीरियंस होगा। अरेंजमेंट समय समय पे हम रिव्यू करते रहते हैं और ठीक ठाक काम चल रहा है। आप यहाँ पे खुद देख रहे हैं, आज रात तक काफी काम हमारा फाइनल स्टेज पे आ जाएगा, तो कल तक सारा खत्म हो जाएगा। दिल्ली विधानसभा निर्वाचनाय अधिसूचना कतिपयदिनाभ्यन्तरे एव जायेत। सर्वाणि अपि राजनीतिकदलानि निर्वाचनसङ्गरे भद्रप्रदर्शनाय सिद्धानि सन्ति। दिल्ली विधानसभा निर्वाचनमालक्ष्य भारतीय जनता पार्टी इति दलेन प्रचारगीतम् एकं प्रकाशितमस्ति। एतस्मिन् गीते दिल्ली प्रशासनस्य मिथ्याप्रतिज्ञाः, परिवर्तनस्थितिं च आलक्ष्य विवरणादिकं कृतमस्ति। बिहारराज्ये राष्ट्रीय जनतादल प्रमुखस्य लालू प्रसाद यादवस्य दलपरिवर्तन प्रस्तावस्य सन्दर्भे मुख्यमन्त्रिणः नीतीशकुमारस्य प्रतिक्रिया अधुना समक्षम् आगता। नीतीशकुमारः उक्तवान् यत् एतैः जनैः किमपि कार्यं न कृतम्। भारतीय तटरक्षकबलस्य एकम् उदग्रयानं गुजरातराज्यस्य पोरबन्दरे दुर्घटनाग्रस्तं जातं, यस्मिन् जनत्रयं दिवङ्गतं। मृतकेषु 2 विमानचालकौ एकश्च वायवीयान्वेषकः सम्मिलिताः सन्ति। प्रशिक्षणावधौ उदग्रयानम् इदं दुर्घटनाग्रस्तं जातं। दुर्घटनावधौ व्रणिताः वायुयानचालकदलसदस्याः पोरबन्दरस्थिते शासकीयचिकित्सालये प्रवेशिताः आसन्, यत्र एते मृताः घोषिताः। दुर्घटनायाः अस्याः कारणानि निरीक्षणदलेन अन्विष्यन्ते। इयं दुर्घटना पोरबन्दरतटरक्षकवायुसेनायाः अन्तर्वर्तिनि क्षेत्रे दुरापादितं गता। प्रयागराजनगरे महाकुम्भः समारभ्यमानः अस्ति। महाकुम्भे शनैः शनैः सतां साधूनां च आगमनं जायमानमस्ति। अवधेयमस्ति यत् एतस्य मासस्य 13 दिनाङ्कात् समारप्स्यमाणे एतस्मिन् महाकुम्भे अनेके मठप्रमुखाः सम्प्राप्यमाणाः सन्ति। जूना अखाड़ा द्वारा श्रद्धालूनां सतां च कृते भोजनव्यवस्था तत्र क्रियते। जूना अखाड़ा महाकुम्भे एतस्मिन् सर्वप्रथमं स्नानं करिष्यति।
उत्तरभारते शैत्येन निहारेण च सामान्यं जनजीवनं प्रभावितं जायमानमस्ति। प्रातः आरभ्य अतिनिहारः व्याप्तः अस्ति, येन विभिन्नेषु क्षेत्रेषु दृश्यता शून्यतां गता। अतिनिहारेण वाहनानां गमनागमनं प्रभावितमस्ति। दिल्ली विमानपत्तने अपि विमानसेवा एतैः कारणैः प्रभाविता अस्ति। एतस्मिन्नेव क्रमे पर्वतीयक्षेत्रेषु हिमपातकारणेन तापमानम् अपचितम्। हिमाचलप्रदेशे तापमानं शून्यात् अपि अधः अङ्कितः। ऋतुविज्ञानविभागानुसारं जम्मूकाश्मीरस्य अधिकांशक्षेत्रेषु अल्पमात्रायां हिमपातः सम्भाव्यते। सममेव काश्मीरस्य काजीगुडे न्यूनतमतापमानं शून्यात् 6 डिग्री सेल्सियस् मितम् अङ्कितं गतम्। अपरतः उत्तराखण्डे तापमानं सामान्यम् अनुमीयते। मैक्सिको देशस्य विलाहेर्मोसा इत्यत्र एकस्यां मधुशालायां जाते आक्रमणे 5 जनानां मृत्युः अभवत्। प्रायः रात्रौ 9 वादने अज्ञाताक्रमणकारिभिः मधुशालां प्रविश्य अनवरतं गोलिकाक्रमणं समारब्धम्। घटनायाम् एतस्याम् अनेके जनाः व्रणिताः सन्ति इत्यपि सूचना अस्ति। स्थानीय आरक्षिभिः ससमयं प्राप्य व्रणिताः चिकित्सालयं प्रवेशिताः, किन्तु व्रणितेषु एकः चिकित्सावधौ मृत्युम् उपगतः। आरक्षकदलेन आक्रमणकारिणाम् अन्वेषणं क्रियमाणमस्ति, परं साम्प्रतं यावत् न कश्चनपि निगडितः इति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।